यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैष्णपायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं सत्तुवन्तः कं कर्मच्चन्तः प्राप्नुयुर्मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मच्युते जन्तुजन्मसंसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवं नन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोऽतिथः तमेव चार्यन्ति नित्यं भक्त्या पुरुषमव्ययं ध्यानस्तुवन्मनसश्च यजमानस्तवमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भुवम् एषमेव सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरचैर्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो मद्ब्रह्मा परमं यः परायणः पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययं पिता यत्तः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नामसहस्रेण मे शृणु पापभयापहं यानि नामानि गुणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। विष्णोर्नामसहस्रस्य वेदव्यासो महान् ऋषिः छन्दोनुपुष्प तथा देवः भगवान् देवकीसुतः अमृतासुद्भ्रवो बीजं शक्तिदेवकीनन्दनः त्रिसामाहृदयं तस्य शान्तयर्थे विनिर्युज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमं विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। श्री विष्णु सहस्रनाम स्तोत्र। ओम विश्वं विष्णुवष्टकारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः स्थाणुभूतादिनिर्धर्यः संभवो भावनो भर्ता प्रभवः प्रभुवीश्वरः
स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वप्नः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रेमयो हर्षिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुतस्वष्टा स्थविष्ठः स्थविरोधुर्वः अग्राः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभुतस्त्रिक्कुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुतमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धः सिद्धधीः सर्वादिरच्युतः वृषाकपिरेत्मात्मा सर्वयोगविनिःसृतः वसुर्वसुमनाः सत्याः समात्मा सम्मेतः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रु विश्वयोनिः शुचिस्रवः अमृतः शाश्वतस्त्राणुर्वरारोहः महातपः सर्वज्ञः सर्वविद्भानुर्विश्वसेनो जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दृष्टः चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता शश्निर्नूर्न जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुजितः अतीन्द्रः सङ्ग्रहः सर्गो दैत्यात्मा नियमो यमः वेदो वेद्यः सदा योगी विरहा माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्दस्यप्युः श्रीमान् मेत्यात्मा महादृधिक महिश्वासो महीभर्ता श्रीनिवास सन्तां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दाम्पतिः ऋचिर्दमनोहंसः सुपर्णो भुजगौतमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदिक्सिंहः सन्धाता सन्धिमानस्थिरः अजो दुर्मत्सणः शास्ता विश्वात्मा सुरारिः गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो अनिमिषस्त्रग्रवी वाचस्पतिरुदारधीः अग्रणी गार्मणिः श्रीमान् ज्ञान्यो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात आवर्तनो निवृत्तात्मा संवृत्तः सम्पर्दनः अहः संवर्तको वह्निरनीलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभूगविभुः सत्कृता सत्कृतः साधुजरः नरनारायणो नरः असंख्येयो अप्रेम्यात्मा विशिष्टः शिष्टकुञ्चछुचिः सिद्धार्थः सिद्धः संकल्पः सिद्धदिदः सिद्धदिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः
नैकरूपो बृहद्रूपः सिपिशिष्टः प्रकाशनः ओजस्तेजोधूतिधरः प्रकाशात्मा प्रतापनः रुदधः स्पष्टक्षरो मन्तश्चन्द्रासुरभास्करधुतिः अमृतां सुद्भवो भानुः ससविन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवनाथः पवनः पावनो अनलः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगाधिकृतधुगार्वर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित इष्टो अविशिष्टः शिष्टः शिखण्डी नहुसो नृप्सः क्रोधः क्रोधकृतकर्ता विश्वबाहुर्मधीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानं प्रमतः प्रतिष्ठितः स्कन्दः स्कन्धरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरनन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः सतावर्तः पद्मी पद्मनिवेक्षणः मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृतः मर्दधीर्दधो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सर्वो भीमः सम्यग्यो हविहरिः सर्वलक्षणलक्षणो लक्ष्मीवानस्मितिञ्जन्यः विक्षरो रोहितो मार्गो हेतुदार्मोदरः सः महीधरो महाभागो वेगमानमितासनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परधिधरः परमस्पष्टः सन्तुष्टः पुष्टः सुभेक्षणः रामो विरामो विरजो मार्गो नय्यो अनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुः सुदर्शनः कालः परमेष्टिपरिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्तविष्ठो भूधर्मयुपो महामख नक्षत्रनेमि नर्चमि क्षमः क्षामः समीहना यज्ञ इज्यो महिज्यश्च कर्तुः सत्तां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुक्तमं सुव्रतः सुमुखः सुक्षमः सुघोषः सुखदः सुहृतः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृतः वत्सरो वत्सलो वत्सयी रत्नगर्भो धनेश्वरः धर्मगुप्तधर्मकृतधर्मी सदस्थक्षरमक्षरम् अविज्ञाता सहस्रानुविर्धाता कृतलक्षणः गवस्तिं नेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभूद्रुधः
उत्तरो गोपतिगोर्पता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतपः सोमः पुरुजित्पुरुषतमः विनयो जयः सत्यसन्धो दासाहः सत्त्वंपतिः जीवो विनीता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरन्तात्मा महोदधिशयो अन्तकः अजो महाहर्यः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महासङ्घ कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकादि गृहो गम्भीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गो अजितः कृष्णो दृढः सङ्कर्षणोच्चयुतः वरुणो वारुणो वक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुध आदित्यो ज्योतिरादित्यः सहिष्णुगुरुगतिस्तमः सुधन्वा खण्डपरशु दारुणो द्रविडपदः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिशामा सामगः साम निर्वाणं भेषजं भीषकं सन्न्यासकृच्छ्रमः शान्तो निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदः स्पष्टा कुमुदः कुवलेशयः गोहितो गोपति गोर्पता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छ्रीवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतांवरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाशयः स्वच्छः स्वङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विदित्यात्मा सत्कीर्तिश्चिन्न संशय उद्दीर्णः सर्वोच्चः शूरनीशः शाश्वतस्थिरः भूषयो भूषणो भूति विरशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो अप्रतिरथः पद्मुनो अमितविक्रमः कालनेमि निहावीरः शौर्यः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देश्य वपु विष्णु वीर्यो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मा कृद्ब्रह्मा ब्रह्मा ब्रह्मा विवर्धनः ब्रह्मा विद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मा महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः सत्त्वयः सत्त्वप्रियः स्तोत्रं स्तुतिस्तोत्रारणप्रियः पूर्णः पुरितयिता पुण्यः पुण्यकीर्तिर्नामयः मनोज्वस्थिरकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाः हविः सद्गतिः सत्कृतिः सत्ता सद्बुद्धिः सत्परायणः सुरसेनो यदुश्रेष्ठः सनिवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो अनलः दर्पः दर्पदो दृप्तो दुर्धरो अथा पराजितः
विश्वमूर्ति महामूर्ति दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः सत्तमूर्तिः सताननः एको नैकः स वः कः किं यतत पद्ममनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णावर्णो हेमाङ्गो वराङ्गश्चन्दनान्दगदी विरहाविषमः शून्यो घृतासीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रैलोक्यधक सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो धृतिधरः सर्वशस्त्रभृतां वरः प्रग्रेहो निग्रेहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहुश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात समावर्तो अनिवृतात्मा दुर्यजो दुरितकर्म दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः सुतन्तुस्ततन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृत्कर्मा कृतागमः उद्भवः सुन्दरः सुनन्दो रत्ननाभः सुलोचनः अर्को वाजस्सनः रङ्गी जयन्तः सर्वविजयी सुवर्णविन्दुरक्षोभ्यः सर्ववागीश्वेश्वरः महाहृदो महागर्थो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्नन्दः पर्यन्नः पावनो अनिलः अमृतासो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिक्षत्रुतापनः नयग्रोदोदुम्बरो अस्वस्थः सचारुणान्धनिषूदनः सहस्रार्चिरः सप्तजिह्वः सप्तेदाः सप्तवाहनः अमूर्तिरनघो अचिन्तयो भयकृतभयनाशनः अणुबृहत्कृशः स्थूलो गुणभृङ्गी गुणो महान् अधृतः स्वधितः स्वास्यय प्राङ्वंशो वंशवर्धनः भारभृत्कथितो योगी सः कर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् स्वास्तिकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियायी हो हर्यः प्रियकृतप्रीतिवर्धनः विहाय सगति ज्योतिः सुरुचिरुहुतभुगविभुवः रविर्विलोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदा महर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्ति तदः स्वस्ति कृतस्वस्तिक स्वस्ति स्वस्ति भूस्वस्ति दक्षिणः अरुद्रः कुण्डलिचक्री विक्रमयूर्जितशासनः शब्दादिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणः चिमणामक्वरः विद्वत्मो वित्तव्ययः पुण्यश्रवणकीर्तनः उत्तरायणो दुष्कृतिः पुण्यो दुःस्वप्नासनः विरहारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तसिर्जितमन्युभर्यापः चतुर्स्रो गम्भीरात्मा विदिशो व्याधिशो दिशः
अनार्दि भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्म जन्मादिर्विमो भीमपराक्रमः आधारनिलयो अधाता पुष्पहासः प्रजागरः उद्धवर्गः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेत्तात्मा जन्ममृत्युजरातिगः भूभुर्वः स्वस्वरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृदज्ञ कृतज्ञ यज्ञभुज्ञसाधनः यज्ञान्तकृतज्ञ गृहामन्नमन्नान्द एव च आत्मयोनिः स्वयं जातो व्याख्यानः सामगायनः देवकीनन्दन स्पष्टाचितिसः पापनाशनः शङ्खभ्रन्नन्दकी चक्री साङ्गधन्वा गदाधर रथाङ्गपाणिरक्षोभ्य सर्वप्रहराणयुधः सर्वप्रहराणायुधः ॐ नमः इति वनमाली गदी साङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णु वासुदेवो अभिरच्यतु फलश्रुतिश्लोकाः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात्किञ्चित् सोऽन्मुनेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् क्षुद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयाद्धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात्मकामी प्रजार्थी प्राप्नुयात्मप्रजाम् भक्तिमान्यः सदोत्थाय शुचिस्तदगतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यस्य प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलं श्रियमाप्नोति श्रेयप्राप्नोत्ययनोत्तमम् न भयं कचिदानप्नोति वीर्यं तेजश्च विन्दति भगवत् रोगो दुधिमान बलरूपगुणान्वित रोगार्तो मुच्यते रोगाद् ब्रदधो मुच्यते बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतान्पन आपदः दुर्गाण्यतीततरस्त्यायसु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवार्षयो मृत्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मा सनातनम् न वासुदेवभक्तानाम् अशुभं विधेत कुञ्चित् जन्म मृत्यु जरा व्याधि भयं नैव्योपजायते इमं स्तवं धियानः श्रद्धा भक्ति समन्वितः युज्येताम् सुखशान्ति श्रीधृति समृद्धि कीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे धौः स चन्द्राकर्णक्षत्रकं दिशो भूर्महो दधिः वासुदेवस्य वीरेण विदितानि महात्मनः ससुरासुरगन्धर्वं सय्यछोरगराक्षसं जगदेशे वर्ततेदं कृष्णस्य सचराचरं
इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानान्माचार प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरचयुतः रसयः पीतरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणवद्वं योगो ज्ञानं तथा साङ्ख्यं विद्याः शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानम् एतत्सर्वं जनार्दनात् एको विष्णु महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान्यव्याप्य य भूतात्मा भुङ्गते विश्वं भुग्व्ययः इमं सत्वः भगवतो विष्णो व्यासेन कीर्तितं पठेद इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्पराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवान् उचावः यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नमः इति व्यास उवाच वासनाद वासुदेवस्य वासिन्तन ते जगन्मय सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ते ॐ नमः इति पार्वती उवाच केयोपायन् लघुना विष्णो नाम सहस्रकं पठन्ते ते पण्डितै निर्येतं श्रोतुमिच्छामहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानने ॐ नमः इति ब्रह्मा उवाच नमो अस्तवन्नन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनामे पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्रीसहस्रकोटियुगधारिणे ॐ नमः इति संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिधुर्वा निमित्तमतिमर्म श्रीभगवान् उवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्यपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे अनन्याश्चिन्तयन्तो मां ये जनाः पर्यपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्तय नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति
कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यदत सकलं परस्मै नारायणायेति समर्पयामि नारायणायेति समर्पयामि।